श्रीगुरुभ्यो नमः। हरिः ओं। नेत्रलिङ्गः ओं गेतवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षिताय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। तिष्ठन्तु भूतदशाचाः ये देवं बालकाः ये तेषां ब्रह्मकर्मसमर्पयेतं भोः अम्बुवाहं सुवाह ॐ महः वञ्जनः वन्दवः ॐ सत्यं मूलच्छद्रुदेन्यं भगवत्सन्ध्ययनः प्रचलितमापोज्यतिरसमतं ब्रह्मभोर्भोस्वरं श्रीभगवदाग्नेय भगवत्प्रीत्यर्थं शुभे शोभने द्वितीयमुहूर्ते श्रीमहाविष्णुराग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्दरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभजलो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायामस्यां शुभजलो यजमानस्य गोत्रस्य नामधेयस्य गौतमस्य गोपालाचार्य सत्यवतनाम्निस्य यामिनीनाम्निस्य धामिनीनाम्निस्य सहकुटुम्बानां गौतमस्य मणिरामाचार्यनाम्निस्य लक्ष्मी अष्टमानाम्निस्य सहकुटुम्बानां गौतमस्य कृष्णमाचार्यनाम्निस्य सूर्यमणिनाम्निस्य ऐश्वर्यनाम्निस्य हेमन्तनाम्निस्य सहकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीपनाम्निस्य कल्याणीनाम्निस्य अक्षितलक्ष्मीनाम्निस्य ऋतिकानाम्निस्य सहकुटुम्बानां जनार्दनभद्रस्य अशोकचार्यनाम्निस्य लक्ष्मीवाहिनां सन्तोषकुमारस्य नवज्योतिनाम्निस्य कार्तिकेयनाम्निस्य अनुप्रियानाम्निस्य स्वातिनाम्निस्य सहकुटुम्बानां पुण्यभद्रस्य अशोक यादवनाम्निस्य रूपालीनाम्निस्य कौशिकनाम्निस्य तोरल यादवनाम्निस्य सहकुटुम्बानां सुवर्णस्य गोत्रस्य चन्द्रमूर्तिनाम्निस्य वैशालीनाम्निस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डिनाम्निस्य श्रीदेवीनाम्निस्य साईमनस्विनाम्निस्य साईमनोजरनाम्निस्य सहकुटुम्बानां शिरसालगोत्रस्य नारायणनाम्निस्य अन्नपूर्णशशाङ्कसेनं च कृष्णसेनं सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनाम्निस्य उमानाम्निस्य साईप्रथमरेड्डिनं सहकुटुम्बानां यज्ञलगोत्रस्य शरच्चन्द्रारेड्डिनं सुप्रियानाम्निस्य रविकानाम्निस्य भगवान् रेड्डिनाम्निस्य शोभानाम्निस्य सहकुटुम्बानां कुर्धनालगोत्रस्य हर्षवर्धनरेड्डिनाम्निस्य मनीषानाम्निस्य नरसिंहरेड्डिनाम्निस्य इन्दुमतीनां सहकुटुम्बानां सांख्यांशगोत्रस्य श्रीशरणनाम्निस्य विजयलक्ष्मीनाम्निस्य श्रीगन्धनाम्निस्य अनुषानाम्निस्य वर्णिकानाम्निस्य श्रीनाथनाम्निस्य स्रवन्तीनाम्निस्य सहस्रं सहकुटुम्बानां कश्यपपुत्रस्य मुकेश जयसिंहनाम्निस्य सोनिनाम्निस्य विकासांच अभिषेकान् सहकुटुम्बानां चिरकुनालगोत्रस्य महिपण्डिताम्निस्य मन्दिराणाम्निस्य यशवन्तरेड्डिनाम्निस्य कवितानाम्निस्य सहकुटुम्बानां शिवसेनगोत्रस्य मनोचार्यनाम्निस्य सुजातानाम्निस्य कृष्णानाम्निस्य बालदेवनाम्निस्य सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणानाम्निस्य लक्ष्मीनां सहकुटुम्बानाम् अपोनस्य गोत्रस्य वंशीकृष्णनाम्निस्य हिमजनं सहकुटुम्बानां वैद्युतिमहादेशगोत्रस्य विजयकुमारनाम्निस्य कल्याणीनाम्निस्य विष्णुवर्णिकानाम्निस्य जीवन सूर्यनाम्निस्य सहकुटुम्बानां विभृजट्लगोत्रस्य विकासनाम्निस्य पावनीनाम्निस्य लक्ष्मीश्रीनाम्निस्य वैभवनाम्निस्य सहकुटुम्बानां अक्षतलगोत्रस्य भानुशङ्करनायडुनाम्निस्य अनितानायडुनाम्निस्य रवियानन्दनायडुनाम्निस्य निधानायडुनाम्निस्य सहकुटुम्बानां गुल्पालगोत्रस्य मल्लेशनाम्निस्य नागमणिनाम्निस्य परमेश्वरन् साहित्यनाम्निस्य माधवनं सहकुटुम्बानां पलगोत्रस्य नागवेङ्कटसन्दीपनाम्निस्य मौनिकानाम्निस्य ज्ञानतीर्थनाम्निस्य वेङ्कटरावनाम्निस्य श्यामलानाम्निस्य सहकुटुम्बानां क्षणकुलगोत्रस्य नरेशनाम्निस्य नागराणीनाम्निस्य मणेश्वरन् सात्विकनाम्निस्य मन्वितनाम्निस्य मणिमनं सहकुटुम्बानां पहिलिपालगोत्रस्य बाबूरावनाम्निस्य शिवकुमारिणां च कृष्णकिरणनाम्निस्य वैनी कार्तिकनाथ दीप्तिमालिनां च कियानाम्निस्य रोहितानं सहकुटुम्बानां
विप्पलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौलिकानन्दस्य ज्ञानजितिन्दन्दस्य वेङ्कटरमणस्य श्यामलनं सहकुटुम्बानं क्षणकुलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मणेश्वरनन्दस्य सात्विकनन्दस्य मन्मिटनन्दस्य मनम्मानं सहकुटुम्बानं वैदिपालगोत्रस्य बाबूरानन्दस्य शिवकुमारिनन्दस्य कृष्णगिरिनन्दस्य विनय कार्तिकनन्दस्य दीप्तिमधुरनन्दस्य केयानन्दस्य रोहितनन्दस्य सहकुटुम्बानं पशुपनिलगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारं सूर्यतनन्दस्य सहस्रनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानं यालकुलगोत्रस्य मोहन रेड्डनन्दस्य वाणीनन्दस्य ऋषिकेशरेड्डनन्दस्य सहकुटुम्बानं चिलकुनोलगोत्रस्य वेणुगोपालरेड्डनन्दस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डनन्दस्य हरिवर्धनरेड्डनन्दस्य सहकुटुम्बानं पशुपनिलगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौर्यतेजनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणनन्दस्य सहकुटुम्बानं भारद्वाजगोत्रस्य फणिरामनन्दस्य शेषुनन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानं कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य अतीशगौडनन्दस्य सुचरितानन्दस्य आदित्यगौडनन्दस्य कृतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य सहकुटुम्बानं कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानं कौण्डिन्यगोत्रस्य नागभूषणगौडनन्दस्य स्वरूपिणन्दस्य साहित्यगौडसङ्गीतानन्दस्य सहकुटुम्बानं जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य शरणानन्दस्य फल्गुणं सहकुटुम्बानं रामाञ्जगोत्र सन्दीपनन्दस्य श्रवणं श्रेयाङ्कानन्दस्य सहकुटुम्बानं भाषणब्रह्मणगोत्रस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य अकङ्कनन्दस्य सहकुटुम्बानं रविकुलगोत्रस्य चन्द्रमौलिनन्दस्य मकलादेवीनन्दस्य पृथ्वीनन्दस्य सुष्मानन्दस्य निर्वेनन्दस्य सहकुटुम्बानं नागस्य गोत्रस्य चन्द्रस्वरूपपात्रनन्दस्य प्रवलिनं सयनं सहकुटुम्बानं मिथुनकुलगोत्रस्य ईश्वररावनं सत्यवतीनन्दस्य लोकेशनन्दनन्दस्य गुरुचरणनन्दस्य मिहिरानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य नीतुनन्दस्य निधीश्रीनं सहकुटुम्बानं आत्रेयसगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बानं कौण्डिन्यगोत्रस्य कनकराजनन्दस्य स्थितानन्दस्य ऋत्विकान् साईरक्षितानन्दं सहकुटुम्बानं मुक्मीलगोत्रस्य शिवशङ्कररेड्डनन्दस्य ज्योष्ठानन्दस्य साईष्ठानन्दस्य अभिनवनं सहकुटुम्बानं जलहरगोत्रस्य पवनकुमारनन्दस्य पद्मावती कृण्मयनं सान्विनं सहकुटुम्बानं वसिष्ठमहार्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य इक्षितानन्दस्य जयरामरुणं सहकुटुम्बं दक्षिणमहाबलिगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजनन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सहकुटुम्बानं मार्कण्डेयगोत्रस्य अच्युतरमणस्य सुवर्णं संहितानन्दस्य चरितानन्दस्य सहकुटुम्बानं माधुरसगोत्रस्य साम्बशिवदीपकनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानं वसिष्ठमहार्षगोत्रस्य साईदिनेशनन्दस्य श्रवणनन्दस्य श्रीरामनन्दस्य सहकुटुम्बानं मार्कण्डेयगोत्रस्य राममोहनरावनन्दस्य रेणुकानन्दस्य साईप्रीक्षानन्दस्य प्रीतिनन्दं सहकुटुम्बानं चन्द्रकुलगोत्रस्य संतोषकुमारं नलितानन्दस्य वेङ्कटम्बानं सहकुटुम्बानं गौतमसुगोत्रस्य पट्टाभि रामासरिनन्दस्य माधवनन्दस्य सहकुटुम्बानं आत्रेयसुगोत्रस्य हेमन्तनन्दस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीप्रख्यानन्दस्य सहकुटुम्बानं गुरोर्गोत्रस्य रवीन्द्रनाथरेड्डनन्दस्य सुभाषरेड्डनन्दस्य निहारिकारेड्डनन्दस्य कार्तिकरेड्डनन्दस्य रामसुब्बारेड्डनन्दस्य नागलक्ष्मीनन्दस्य सहकुटुम्बानं
वृषभर्षगोत्रस्य नूतनसविषयानं सह कुटुम्बानां वृषभर्षगोत्रस्य प्रवीणकुमारनन्दस्य उमानन्दस्य प्रत्येकनन्दस्य मानसीनन्दस्य सह कुटुम्बानां मुच्चम्बडिगोत्रस्य सरोजिनीबाईनन्दस्य भाग्यनन्दस्य श्रीनिवासनन्दस्य कवितानं सिद्धार्थनं सहस्रणं सह कुटुम्बानां विद्यार्धनन्दस्य सह कुटुम्बानां सहस्रनन्दस्य सह कुटुम्बानां सोमराजगोत्रस्य इंदिराबाईनन्दस्य मोहन चौकुमारनन्दस्य श्रुतिनन्दस्य अभिषेकनन्दस्य सह कुटुम्बानां पुलिगोत्रस्य राजेन्द्रनन्दस्य निर्मलनितीशनन्दस्य प्रणीशनन्दस्य सह कुटुम्बानां गुरसालगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य अथित्रिनन्दस्य रियांशनन्दस्य सह कुटुम्बानां भारद्वाजगोत्रस्य प्रत्युषानन्दस्य उमानन्दस्य विनायकनन्दस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरीनन्दस्य अच्युतनन्दस्य आरुषनन्दस्य सह कुटुम्बानां सौरभगोत्रस्य विश्वनाथप्रतापयादवनन्दस्य सजनानन्दस्य श्रेयांशयादवनन्दस्य नितीक्षयादवनन्दस्य सह कुटुम्बानां अश्विनीगोत्रस्य अशोककुमारं शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य दियानन्दस्य स्निग्धानन्दस्य सह कुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्दस्य मंजुलानन्दस्य निरादानन्दस्य तेजस्वीनन्दस्य मेधस्वीनन्दस्य देवांशनन्दस्य सह कुटुम्बानां वडगरेश्वरस्य सत्यवती देवनन्दस्य फणिकुमारनन्दस्य श्री गौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य भारत शारदानन्दस्य रमेश स्वातिनन्दस्य श्रीरामनन्दस्य सह कुटुम्बानां दुर्गलगोत्रस्य दयानन्दयादवनन्दस्य वरलक्ष्मीनन्दस्य अर्जुननन्दस्य पारशारदानन्दस्य रम्यस्वातिनन्दस्य श्रीरामनन्दस्य सह कुटुम्बानां सुवर्णगोत्रस्य दयानन्दयादवनन्दस्य वरलक्ष्मीनन्दस्य वाणीशनन्दनन्दस्य नागराजयादवनन्दस्य सह कुटुम्बानां पूलमालगोत्रस्य रोशननन्दस्य इन्दुनन्दस्य अच्युतनं निष्ठानन्दस्य सह कुटुम्बानां कन्नगुलगोत्रस्य साईकिरणनन्दस्य प्रतिभाषण्मुखनन्दनं सह कुटुम्बानां पूसलगोत्रस्य नरसिंहानन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरनन्दस्य लतानन्दस्य सह कुटुम्बानां पूसलगोत्रस्य गीतश्रीनन्दस्य राजुनन्दस्य चन्द्रहासनन्दस्य पुनर्रामिनं सह कुटुम्बानां भारद्वाजगोत्रस्य रतनबालनन्दस्य संध्याराणीनन्दस्य ऐश्वर्यानन्दस्य हर्षितानन्दस्य कार्तिकेयराजनन्दस्य सह कुटुम्बानां जमदग्निगोत्रस्य शङ्कररावनन्दस्य शोभाराणीनन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य श्रियानन्दस्य सह कुटुम्बानां कौंडिन्यगोत्रस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धननन्दस्य सह कुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसादरेड्डनन्दस्य ज्योतिनन्दस्य विजेन्द्रप्रसादरेड्डनन्दस्य पुनीतप्रसादरेड्डनन्दस्य सह कुटुम्बानां परशुरामगोत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य आरुद्रमार्यनं सह कुटुम्बानां कौंडिन्यगोत्रस्य वासुगौडनन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य यशस्विनन्दस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य हनुमन्तनन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य रुक्मिणमादित्यनं सह कुटुम्बानां सनातनगोत्रस्य रघुचरणनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य सिन्धुचरणं सह कुटुम्बानां सनातनगोत्रस्य लोकश्रीनन्दस्य अरुणनन्दस्य
पिन्नलानस्य जयमानस्य निर्मलवत्रस्य कोटीश्वररावणस्य शेषकुमारनामस्य वेङ्कटसायनामस्य अर्षितानामस्य सहकुटुम्बानां गार्गीगोत्रस्य संध्याराणामस्य रविनामस्य भास्करं सहकुटुम्बानां पारकीगोत्रस्य सोमय्यनामस्य रूपादेवीनामस्य शरण्यनामस्य दिग्विशानामस्य दिनेशानां सहकुटुम्बानां शिवगोत्रस्य साईकिरणामस्य हेमलतानामस्य शैलजानामस्य पद्मनामस्य सहकुटुम्बानां दुर्बालगोत्रस्य सुधाकरनामस्य सरोजनामस्य वंशीकृष्णनामस्य हरिदिव्यानामस्य स्वराबेबीनामस्य मयूखनामस्य सहकुटुम्बानां चंद्रपालवज्रस्य हरिप्रसादरेड्डान्यस्य ज्योतिनाम्यस्य जितेन्द्रप्रसादरेड्डान्यस्य विनीतप्रसादरेड्डान्यस्य सहकुटुम्बानां कौण्डिन्यवज्रस्य जयरामगौडनाम्यस्य राणीनाम्यस्य अरुणकुमारनाम्यस्य निकितानाम्यस्य हर्षवर्धनां सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारनाम्यस्य लतादेवीनाम्यस्य आरोग्यनाम्यस्य आर्यनाम्यस्य सहकुटुम्बानां नाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुदेवनाम्यस्य काव्यानाम्यस्य प्रणवीनाम्यस्य यशस्विनाम्यस्य सहकुटुम्बानां अरुट्लगोत्रस्य हनुमन्तरावणाम्यस्य लक्ष्मीनाम्यस्य पार्थनाम्यस्य स्वातिनाम्यस्य रुक्मिणीनाम्यस्य आदित्यनाम्यस्य सनातनगोत्रस्य रघुचारिणाम्यस्य लावण्यनाम्यस्य दीपकनाम्यस्य पवननाम्यस्य छन्दोचारिणाम्यस्य सहकुटुम्बानां लोकश्रीनाम्यस्य अरुणनाम्यस्य पिन्नलानाम्यस्य जयमानाम्यस्य सहकुटुम्बानां सनातनगोत्रस्य लोकश्रीनाम्यस्य अरुणनाम्यस्य पिन्नलानाम्यस्य जयमानाम्यस्य सहकुटुम्बानां गुरुनानगोत्रस्य कोटीश्वररावणाम्यस्य शेषकुमारनाम्यस्य वेङ्कटसायनाम्यस्य हर्षितानाम्यस्य सहकुटुम्बानां कार्गिलगोत्रस्य संध्याराणीनाम्यस्य रविनाम्यस्य भास्करनाम्यस्य सहकुटुम्बानां
पालकैगोत्रस्य सोमय्यनन्दस्य उपदेवीनन्दस्य शरण्यनन्दस्य नीतीशनन्दस्य दिनेशनन्दस्य सह कुटुम्बानशवगोत्रस्य साईकिरणनन्दस्य हेमलतानन्दस्य शैलजानन्दस्य पद्मानन्दस्य सह कुटुम्बानं मृदुपालगोत्रस्य सुधाकृष्णनन्दस्य सर्वजनन्दस्य वंशीकृष्णनन्दस्य हृदिव्यानन्दस्य स्वराभिनन्दस्य मयूखानन्दस्य सह कुटुम्बानं टङ्गटूरुगोत्रस्य वरुणकुमाररेड्डनन्दस्य सुष्मानन्दस्य तन्विहानन्दस्य मदनमोहनरेड्डनन्दस्य भूलक्ष्मीदेवीनन्दस्य सह कुटुम्बानं कौंडिन्यगोत्रस्य धनचक्रगौडनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनगौडनन्दस्य सह कुटुम्बानं सनातनगोत्रस्य सिद्धार्थनन्दस्य वेदश्रीनन्दस्य शोभाराणीनन्दस्य सह कुटुम्बानं मैत्रालगोत्रस्य रामभूपालरेड्डनन्दस्य श्रावणीनन्दस्य गोवर्धनरेड्डनन्दस्य विजयलक्ष्मीनन्दस्य विजयलक्ष्मणं दशकुटुम्बानं मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य विनीतनन्दस्य प्रत्युषानन्दस्य सह कुटुम्बानं कुमनगोत्रस्य नक्षत्ररेड्डनन्दस्य पद्मानन्दस्य राजेश्वरीनन्दस्य नम्रतानन्दस्य सह कुटुम्बानं यदुबारगोत्रस्य रजनीकान्तनन्दस्य रजनीनन्दस्य उमामहेश्वरनन्दस्य विजयलक्ष्मीनन्दस्य सह कुटुम्बानं वसिष्ठगोत्रस्य विश्वनाथरवीन्द्रनन्दस्य निर्मलानन्दस्य अभिजित्रं सह कुटुम्बानं भारद्वाजगोत्रस्य मदनानन्दस्य निखिलानन्दस्य सह कुटुम्बानं काशमसगोत्रस्य रमादेवीनन्दस्य मनोजानन्दस्य सूर्यरावनन्दस्य सह कुटुम्बानं कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लंराजशर्मानन्दस्य मीनाक्षी देवीनन्दस्य तेजस्वीनन्दस्य सह कुटुम्बानं रङ्गुटोलगोत्रस्य सन्तोषरेड्डनन्दस्य उषश्रीनन्दस्य हंसिनीरेड्डनन्दस्य रचयतरेड्डनन्दस्य सह कुटुम्बानं रचयतरेड्डनन्दस्य सह कुटुम्बानं कौंडिन्यगोत्रस्य वसन्तगौडनन्दस्य साईज्योतिनन्दस्य दीपांशुगौडनन्दस्य नक्षत्रनन्दस्य सावित्रीनन्दस्य सह कुटुम्बानं मुनगोलगोत्रस्य वीरप्रवीणरेड्डनन्दस्य चैतन्यनन्दस्य आयुषनन्दस्य निर्वाणनन्दस्य सह कुटुम्बानं शिवगोत्रस्य इंद्रकुमारनन्दस्य स्टेलानन्दस्य सूर्यकुमारनन्दस्य कार्तिकेयनन्दस्य सह कुटुम्बानं नागेन्द्रमहर्षिगोत्रस्य रजतकुमारनन्दस्य मनीषानन्दस्य रेणुकानन्दस्य धीरनन्दस्य ध्रुवनन्दस्य सह कुटुम्बानं गौतम कुमारन सह कुटुम्बानं गौतमसगोत्रस्य मणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनागरितेशनन्दस्य सह कुटुम्बानं सूर्यकुलगोत्रस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादनन्दस्य कलावतीनन्दस्य सह कुटुम्बानं नन्दीगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणीनन्दस्य सृजनवर्मनन्दस्य लक्ष्मीश्रुतिनन्दस्य प्रियानन्दस्य
ऋषिनन्दस्य सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसोमराजनन्दस्य शिल्पानन्दस्य धियानन्दस्य अर्जुनन्दस्य सहकुटुम्बानां श्रीवत्सलगोत्रस्य जगन्मोहनरावनन्दस्य जगन्मोहनरावनन्दस्य भावनानन्दस्य साईमानसनन्दस्य भारतीनन्दस्य सहकुटुम्बानां राजनाथगोत्रस्य श्रीकल्याणनन्दस्य सुधाराणीनन्दस्य श्रीवैष्णवीनन्दस्य सहकुटुम्बानां रेणुलगोत्रस्य अश्विनरेड्नन्दस्य पावनीनन्दस्य टीनारेड्नन्दस्य रेवंशरेड्नन्दस्य सहकुटुम्बानां बेदरगोत्रस्य राकेशन् सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादनन्दस्य सुब्बलक्ष्मीनन्दस्य वेंकट साई कुमार नंदस्य श्रमिका गौरी प्रिया नंदस्य सहकुटुम्बानां सुवर्णसुगोत्रस्य अग्निवेट्टनन्दस्य श्रुतिनन्दस्य आरुष्नन्दस्य ज्ञानेश्वरनन्दस्य रत्नमालानन्दस्य सहकुटुम्बानां सुवर्णसुगोत्रस्य अग्निवेट्टनन्दस्य श्रुतिनन्दस्य आरुष्नन्दस्य ज्ञानेश्वरनन्दस्य रत्नमालानन्दस्य सहकुटुम्बानां पर्किगोत्रस्य अरुणकुमारनन्दस्य बबीतानन्दस्य गुणाध्यानन्दस्य गुणवर्धननन्दस्य सहकुटुम्बानां पर्किगोत्रस्य अनिलकुमारनन्दस्य सत्यस्वप्नानन्दस्य सुदीक्षानन्दस्य सुमंसिकानन्दस्य चन्द्रकलानन्दस्य सहकुटुम्बानां शिल्पगोत्रस्य मोहन रेड्नन्दस्य उचितानन्दस्य श्रीलवनीतनन्दस्य श्रीलक्ष्मणानन्दस्य राजा रेड्नन्दस्य सहकुटुम्बानां कमण्डलगोत्रस्य रङ्गैगौण्डनन्दस्य गङ्गम्मानन्दस्य सैरामगौण्डनन्दस्य तुलसीनन्दस्य सहकुटुम्बानां श्रीशैलगोत्रस्य वेङ्कटगुरुचरण कार्तिकनन्दस्य राजनन्दस्य अंजमानन्दस्य कृष्णानन्दस्य गंगावन्नन्दस्य श्रीकान्तनन्दस्य मुरळीनन्दस्य जयकुटुम्बानां रजिकामगोत्रस्य राधाकृष्णनन्दस्य मतानन्दस्य दीपकनन्दस्य वैशालीनन्दस्य वेङ्कटरावनन्दस्य लीलानन्दस्य सहकुटुम्बानां अश्वरेड्डिगोत्रस्य श्रीकान्तनन्दस्य मतानन्दस्य श्रीयानन्दस्य मुकुन्दनम् अनुराधानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारनन्दस्य ऋषिकेशनन्दस्य श्रीलक्ष्मीनन्दस्य नवीननन्दस्य अभिज्ञानन्दस्य सहकुटुम्बानां रेसलगोत्रस्य चन्द्रशेखररेड्डनन्दस्य माधुरीनन्दस्य साईकृष्णरेड्डनन्दस्य वज्रम्मानन्दस्य सहकुटुम्बानां पार्वतीकुलगोत्रस्य पुल्लयनन्दस्य हेमलतानन्दस्य सिद्धार्थशैलेन्द्रनन्दस्य तैजेन्द्रनन्दस्य भार्गवीनन्दस्य तारुहासिनीनन्दस्य पुनर्रविनन्दस्य सुरतेजानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौण्डनन्दस्य रजितानन्दस्य हर्षवर्धनन्दस्य परिणयनन्दस्य सहकुटुम्बानां
गिरिशेट्लवर्गस्य प्रभाकरेड्डन्यस्य वाणिश्रीनन्दस्य नाग ईश्वरेड्डन्यस्य सह कुटुम्बानां कुण्डलिमणिवर्गस्य नरसिंहनाम्यस्य सुनेत्रानाम्यस्य लक्ष्मीपतिनाम्यस्य गीतानाम्यस्य वेदानाम्यस्य आराध्यानां सहकुटुम्बानां पुलिवर्गवर्गस्य दೊಡ್ಡ वेङ्कटेश्वरनाम्यस्य वेङ्कटेश्वरनाम्यस्य वेङ्कटरत्ननाम्यस्य गणेशनाम्यस्य रमेशनाम्यस्य सह कुटुम्बानां सनातनवर्गस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाम्यस्य रमेशनाम्यस्य सह कुटुम्बानां गिरिशेट्लवर्गस्य वेङ्कटेश्वरनाम्यस्य लक्ष्मीनाम्यस्य वेङ्कटसाईचैतन्यनाम्यस्य सह कुटुम्बानां वराहलभद्रस्य विजयकुमारनाम्यस्य नागलक्ष्मीनाम्यस्य सन्तोषकुमारनाम्यस्य अनुषानाम्यस्य सान्वीनाम्यस्य श्रियानाम्यस्य साईकिरणनाम्यस्य राजेश्वरीनाम्यस्य सह कुटुम्बानां गुड्डगडवर्गस्य नागराजनाम्यस्य कृष्णवेणीनाम्यस्य विनीतानाम्यस्य अक्षतावनाम्यस्य रमलाम्बानाम्यस्य सह कुटुम्बानां श्रीराजगोत्रस्य श्रीनिवासरावनाम्यस्य धनलक्ष्मीनाम्यस्य आदित्यानाम्यस्य पार्थसारथनाम्यस्य कौण्डिन्यगोत्रस्य सुनीलनाम्यस्य श्रीकरनाम्यस्य हिरद्नाम्यस्य चन्द्रनाम्यस्य सह कुटुम्बानां प्रज्ञानेश्वरस्य विजयगोपालनाम्यस्य लक्ष्मीकुमारनाम्यस्य शरच्चन्द्रनाम्यस्य सह कुटुम्बानां आचनाम्यस्य सिद्धान्तिचन्द्रनाम्यस्य सह कुटुम्बानां सुधीष्णसूर्यगोत्रस्य नागभूषणनाम्यस्य ललितानाम्यस्य वीरेन्द्रनाम्यस्य सुमनश्रीनाम्यस्य आश्रितनाम्यस्य नीष्टाम्यस्य आद्यानाम्यस्य यान्शान्यस्य सह कुटुम्बानां योगगोत्रस्य कुमारबाबुनाम्यस्य प्रशान्तनाम्यस्य युर्वेदकुमारनाम्यस्य वेङ्कटरमणनाम्यस्य सह कुटुम्बानां आनन्दमानं सह कुटुम्बानां तङ्गमगोत्रस्य मधुसूदननाम्यस्य पद्मावतीनाम्यस्य हरिप्रसादनाम्यस्य मञ्जुलानाम्यस्य मधुसूदननाम्यस्य रगणानाम्यस्य चन्द्रप्रकाशनाम्यस्य ज्योत्स्नाप्रियानाम्यस्य
ईशानन्यस्य सह कुटुम्बानां हिडिपालगोत्रस्य नरेन्द्ररेड्डन्यस्य लिङ्गारेड्डन्यस्य बसुमतीनन्यस्य विजयभास्करेड्डन्यस्य हरिप्रियानन्यस्य तन्विरेड्डन्यस्य मन्विरेड्डन्यस्य सह कुटुम्बानां निजशत्रुगोत्रस्य किरणकुमारन्यस्य माधवीनन्यस्य चिन्मयादित्यनन्यस्य पिङ्गन्नन्यस्य सुभद्रनन्यस्य सह कुटुम्बानां भागकालगोत्रस्य लिङ्गन्नन्यस्य लावण्यनन्यस्य अञ्जनानन्यस्य मणिहासनन्यस्य सह कुटुम्बानां चण्डीश्वरगोत्रस्य विवेकानन्दनन्यस्य लीलावतीनन्यस्य विक्रमनन्यस्य पद्मनन्यस्य मनसीनन्यस्य हर्षिनन्यस्य सह कुटुम्बानां वेणुलवर्गस्य माधवीनन्दस्य सह कुटुम्बानां अलाडिगोत्रस्य शेखरनन्दस्य सरलितानन्दस्य तीक्षानन्दस्य सरलितानन्दस्य तीक्षानन्दस्य सह कुटुम्बानां कपिलमहर्षिगोत्रस्य राधेश्वरनन्दस्य पुष्पानन्दस्य अभिषेकनन्दस्य श्रुतिप्रियानन्दस्य सह कुटुम्बानां आत्रेयगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिनन्दस्य सत्यबालनागसुन्दरनन्दस्य वेङ्कटसूर्यस्करामसुब्बारानन्दस्य लीलाहरिप्रियानं सह कुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य मालपनं दशकानन्दस्य नितेशं दित्तिकानं सह कुटुम्बानां भार्गवश्वतस्य अभिषेकृष्णनन्दस्य ललितानन्दस्य सह कुटुम्बानां कुटुम्बानां गात्रस्य पट्टाभिरामारावनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यनन्दस्य सह कुटुम्बानां रामनन्दस्य निहारिका सह कुटुम्बानां रेचलगोत्रस्य नरसिंहनन्दस्य ललितानन्दस्य वरुण कुमार नन्दस्य तरुण नन्दस्य वंदना नन्दस्य सह कुटुम्बानां अक्षुतगोत्रस्य सुब्रह्मण्य नन्दस्य पल्लवी नन्दस्य श्रीनन्दस्य साई चरण नन्दस्य सह कुटुम्बानां विनाफलगोत्रस्य श्रीनिवासंस दिव्यानन्दस्य वरुण तेजनन्दस्य सह कुटुम्बानां चण्डीश्वरगोत्रस्य
गोत्रस्य अशोक नाम्नस्य प्रेमलता नाम्नस्य राहुल नाम्नस्य राकेश नाम्नस्य श्यामराव नाम्नस्य कुमार नाम्नस्य दिवाकर नाम्नस्य अनिता नाम्नस्य सहकुटुम्बानां बसवेश्वर गोत्रस्य रमेश कुमार नाम्नस्य सुवर्ण नाम्नस्य कार्तिक नाम्नस्य सहकुटुम्बानां तमिळ गोत्रस्य कृष्णय नाम्नस्य शिवानंद सहकुटुम्बानां मातृगोत्रस्य आदित्य नाम्नस्य निहारिका नाम्नस्य सहकुटुम्बानां जयगोत्रस्य श्रीदेवी नाम्नस्य प्रसन्नलक्ष्मी नाम्नस्य श्रीधन्यस्य सहकुटुम्बानां सुरलगोत्रस्य महेन्द्रयादवनन्दस्य कुमारायणनन्दस्य स्नेहानन्दस्य साईशरणनन्दस्य मनोष्नन्दस्य मल्लिकार्जुननन्दस्य सहकुटुम्बानां सहकुटुम्बानां कौशिकगोत्रस्य अलोककुमार नाम्नस्य संकेतकुमारी नाम्नस्य कुमारी नाम्नस्य दियांश नाम्नस्य सहकुटुम्बानां युवतगोत्रस्य चौर्यकुमार नाम्नस्य उषा नाम्नस्य महाजन संगीतं सहकुटुम्बगोत्रस्य बालाय नाम्नस्य धनाबाबु नाम्नस्य आनंद नाम्नस्य सौजन्य नाम्नस्य रामश्री लक्ष्मी नाम्नस्य अमिता श्री लक्ष्मी नाम्नस्य सहकुटुम्बानां वेदलसगोत्रस्य रामकृष्ण नाम्नस्य सीता लक्ष्मी नाम्नस्य श्रीलक्ष्मी नाम्नस्य अन्नपूर्णा नाम्नस्य सहकुटुम्बानां आर्यगोपालं गोत्रस्य वेंकटस्वामी नाम्नस्य पद्मावती नाम्नस्य नित्यश्री नाम्नस्य आदित्य नाम्नस्य धन्यमानस्य वेंकप्पनं सहकुटुम्बानां मंत्रेश्वरस्य रतन नाम्नस्य राजेश्वरनं सहकुटुम्बानां अक्षन्द्रगोत्रस्य नरसिंहराव नाम्नस्य स्वप्ना नाम्नस्य लक्ष्मीकांत नाम्नस्य हेमंत नाम्नस्य लक्ष्मी साई नाम्नस्य शारदालं सहकुटुम्बानां सनातन गोत्रस्य बालय नाम्नस्य जनाबाबु नाम्नस्य आनंद नाम्नस्य सौजन्य नाम्नस्य तनुश्री लक्ष्मी नाम्नस्य नौमिका श्री लक्ष्मी नाम्नस्य सहकुटुम्बानां बिडिरेगोलगोत्रस्य वेंकटेश नाम्नस्य श्रीदेवी नाम्नस्य मन्विता नाम्नस्य सहकुटुम्बानां तेजगोत्रस्य राघवेश्वरराव नाम्नस्य रमादेवी नाम्नस्य रविकृष्ण नाम्नस्य ध्यादेवी नाम्नस्य धन्यनागशास्त्री नाम्नस्य सहकुटुम्बानां रमणीचक्रगोत्रस्य वेणुमाधव नाम्नस्य मोहिनीशान्ति नाम्नस्य नित्यसाईश्री नाम्नस्य चैत्रसाईश्री नाम्नस्य सहकुटुम्बानां आन्ध्रशिगोत्रस्य श्रीनिवास नाम्नस्य मञ्जुला नाम्नस्य साईकृष्ण नाम्नस्य अखिला नाम्नस्य सहकुटुम्बानां षोडशगोत्रस्य निखिल नाम्नस्य मूषा नाम्नस्य सहकुटुम्बानां कालफलगोत्रस्य महेन्द्र रेड्डी नाम्नस्य गीता नाम्नस्य ऋषिक रेड्डी नाम्नस्य सहकुटुम्बानां चिण्डोजिगोत्रस्य रवि नाम्नस्य राधिका नाम्नस्य अविनाश नाम्नस्य वीरस्वामी नाम्नस्य लक्ष्मी नाम्नस्य सहकुटुम्बानां
शिवगोत्रस्य शङ्करराजनाम्यस्य शैलजनाम्यस्य ओङ्कारनाम्यस्य शिवानिनाम्यस्य सह कुटुम्बानां कुनिकलगोत्रस्य वेङ्कटनारायणाम्यस्य सतीसावित्रिनाम्नि यजुराज श्रीनिवासनाम्यस्य मोहिनीनाम्यस्य सह कुटुम्बानां पैडपालगोत्रस्य कोटवीरवेङ्कटसत्यनारायणवर्मनाम्यस्य कोटवीरवेङ्कटसत्यनारायणाम्यस्य श्रीलक्ष्मीनाम्यस्य साईदुर्गाप्रसादनाम्यस्य वेङ्कटतेजानन्द सह कुटुम्बं नागेश्वरगोत्रस्य श्रीनिवासाम्यस्य स्वातिरायणाम्यस्य शशिकानन्दस्य हरिकानन्दस्य सह कुटुम्बानां कर्मरजगोत्रस्य भानुप्रकाशनाम्यस्य नागरेखानाम्यस्य योगाश्वरनाम्यस्य पाण्डुनाम्यस्य भाग्यमानाम्यस्य सहकुटुम्बानाम् अक्षरगोत्रस्य भिक्षपदनां सत्यमानां श्यामकुमारनाम्यस्य साईकुमारनाम्यस्य सहकुटुम्बानां स्वातीनां सहकुटुम्बानां गार्गीगोत्रस्य श्रीनिवासनाम्यस्य वसन्तानाम्यस्य निहितानाम्यस्य नितिनसायनां सहकुटुम्बानां गणापरमगोत्रस्य साईलुनाम्यस्य लक्ष्मीनाम्यस्य हेमन्तप्रसादनाम्यस्य नन्दिनीनाम्यस्य साईगेन्दरनां सङ्गीतानां सहकुटुम्बानां कौण्डिन्यगोत्रस्य पारिजातनाम्यस्य वेङ्कटेशनाम्यस्य मन्दिरनाम्यस्य लक्ष्मीप्रसन्ननाम्यस्य सह कुटुम्बानां लक्ष्मीप्रसन्नं सहकुटुम्बानां वत्सलगोत्रस्य सत्यानाम्यस्य नागेन्द्रनाम्यस्य नितिन्नाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वेङ्कटकृष्णफणिजानाम्यस्य अञ्जनीविजयकुसुमकुमारनाम्यस्य विष्णुतेजकार्तिकनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीपनाम्यस्य पद्मावतीनाम्यस्य वासन्तनाम्यस्य बालमहेष्टाम्यस्य सहकुटुम्बानां श्री भगवताग्नेय भगवत्प्रीत्यर्थं दशसन्ध्यान्त्री देवी पोषमदेवता पूजां च करिष्यामि ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमस्ते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचितसिंहासनार्थम् अक्षतानि समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आसनशुद्धदेवसानं वस्त्रार्थं पुष्पं समर्पयामि यज्ञोपवीतार्थं मनङ्गलनार्थम् अखिलं समर्पयामि श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ओं जातवेदस्य नमः असोममराति यतोनितः वेदः स्थानाः परुषदति दुर्गाणि स्थानादेव सुन्दन्दरिदात्यग्निहेतामग्निवर्णान्तवसाग्निदन्तीं वैरोचनीं कर्मफले विदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये ततरसिद्धरसे नमः ज्ञेत्वं वारयानव्य अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष्टपृथिवी बहुलानपूर्वे भवातोकायतनयायतन्यो विश्वानिनो दुर्गः जातवेदस्यन्नमनाव दुरितादिवरिषे अग्ने अत्यवं मनसा गुणानो अस्माकं भोक्तविदा तनूनाः मृगनादिलघुग्रहमानमुग्रमग्निगुम्हवेव परमात्तस्तात् तानाः करुषदति दुर्गाणि विस्वाक्षामन्देवो अधिदुरितात्यग्निः प्रत्नाशिरमीड्यो अध्वरे सुधनाश्च होतानव्यसरित्रि स्वंश अग्ने तनुवं विप्रिय स्वास्मभ्येन्द्रसौभगमाय दृष्ट्वा गोभिर्दृष्टमयि योनिषत्तन्दवे इन्द्रविष्णु अणुरेमनागस्य पृष्ठमहितं वदानो वैष्णवी लोक इहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् धूपमाग्रापयामि साक्षात् दीपं दृश्य नैवेद्यं भूर्भुवः स्वः मंत्रपुष्पं राजाधिराजाय प्रथमे ओं ताम्बूलार्धं अक्षतान् अर्पयामि कर्पूरनीराजनम्
समर्पयामि निराजनानन्तरं शुद्ध आचमनीयं समर्पयामि ओम मंत्रपुष्पं राजाधिराजाय तस्मै साहिने नमो वयं वै श्रवणाय ब्रह्मणे समयं कामानि कामकामाय मश्चं कामेश्वरो वै श्रवणोदातुः कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विष्णुमूर्तिषु ओम यज्ञस्त्वं चकारस्त्वम् इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः मन्दताप आपोज्यतिरसमृतं ब्रह्मभूर्भुवस्वरम् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मा शिवो मे अस्य सदा शिवं वेदोक्त सुवर्ण दिव्य मंत्रपुष्पमेव विलक्षणमस्कार शास्त्रनमस्कार अपराधनमस्कार पूजनप्य मन्त्रेन्द्रियाणिनां मध्येन परमेश्वरी यत्पूजितं मया देवी परिपूर्णमिदस्मिन् द्यावानदि षोडशोपचारपूजां समर्पयामि